नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। यावानर्थ उदपाने यावानर्थ उदपाने यावानर्थ उदपाने सर्वतः सम्प्लुतोदके सर्वतः सम्प्लुतोदके सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते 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 मा फलेषु कदाचन मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूर् मा कर्मफलहेतुर्भूर् मा कर्मफलहेतुर्भूर् मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि कर्मजं बुद्धियुक्ता हि कर्मजं बुद्धियुक्ता हि कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः फलं त्यक्त्वा मनीषिणः फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः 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 पदं गच्छन्त्यनामयम् पदं गच्छन्त्यनामयम् पदं गच्छन्त्यनामयम् श्रीभगवानुवाच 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 प्रजहाति यदा कामान् प्रजहाति यदा कामान् प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् आत्मन्यैवात्मना तुष्टः आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते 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 दुःखेषु अनुद्विग्नमनाः दुःखेषु अनुद्विग्नमनाः दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः सुखेषु विगतस्पृहः सुखेषु विगतस्पृहः वीतरागभयक्रोधः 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 स्थितधीर्मुनिरुच्यते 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 यः सर्वत्रानभिस्नेहः यः सर्वत्रानभिस्नेहः यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् तत्तत्प्राप्य शुभाशुभम् तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् यदा संहरते चायम् यदा संहरते चायम् कूर्मोऽङ्गानीव सर्वशः कूर्मोऽङ्गानीव सर्वशः कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः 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 तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते विषया विनिवर्तन्ते विषया विनिवर्तन्ते निराहारस्य देहिनः निराहारस्य देहिनः निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य रसवर्जं रसोऽप्यस्य रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते परं दृष्ट्वा निवर्तते परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय एततो ह्यपि कौन्तेय एततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः पुरुषस्य विपश्चितः पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि इन्द्रियाणि प्रमाथीनि इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य तानि सर्वाणि संयम्य तानि सर्वाणि संयम्य युक्त आसीत मत्परः युक्त आसीत मत्परः युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः
ध्यायतो विषयान् पुंसः संगस्तेषूपजायते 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 संगात् संजायते कामः संगात् संजायते कामः संगात् संजायते कामः कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः क्रोधात् भवति सम्मोहः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो स्मृतिभ्रंशात् बुद्धिनाशो स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु रागद्वेष विमुक्तैस्तु रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् विषयानिन्द्रियश्चरन् विषयानिन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मा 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 प्रसादमधिगच्छति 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 प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां हानिरस्योपजायते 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 प्रसन्नचेतसो ह्याशु प्रसन्नचेतसो ह्याशु प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते बुद्धिः पर्यवतिष्ठते बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चायुक्तस्य भावना न चायुक्तस्य भावना न चाभावयतः शान्तिर् न चाभावयतः शान्तिः न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् अशान्तस्य कुतः सुखम् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरताम् इन्द्रियाणां हि चरताम् इन्द्रियाणां हि चरताम् यन्मनोनुविधीयते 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 तदस्य हरति प्रज्ञाम् तदस्य हरति प्रज्ञां तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि वायुर्नावमिवाम्बसि वायुर्नावमिवाम्बसि तस्माद्यस्य महाबाहो तस्माद्यस्य महाबाहो तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः निगृहीतानि सर्वशः निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः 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 तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां या निशा सर्वभूतानां या निशा सर्वभूतानां तस्यां जागर्ति संयमी तस्यां जागर्ति संयमी तस्यां जागर्ति संयमी यस्यां जागृति भूतानि यस्यां जागृति भूतानि यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः सा निशा पश्यतो मुनेः सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठम् आपूर्यमानम् अचलं प्रतिष्ठम् आपूर्यमानमचलं प्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् समुद्रमापः प्रविशन्ति यद्वत् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे तद्वत् कामायं प्रविशन्ति सर्वे तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी स शान्तिमाप्नोति न कामकामी स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् विहाय कामान्यः सर्वान् विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः पुमांश्चरति निःस्पृहः पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति स शान्तिमधिगच्छति स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ एषा ब्राह्मी स्थितिः पार्थ एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति नैनां प्राप्य विमुह्यति नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि स्थित्वा स्यामन्तकालेऽपि स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति ब्रह्मनिर्वाणं ऋच्छति ब्रह्मनिर्वाणं ऋच्छति हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे